कृष्ण कृष्ण हरे हरे। स्तोक निरुध्यमान मृदुल प्रस्यन्ति मन्दस्मितम् प्रेमोद्भेद निरर्गल प्रसृमर प्रव्यक्तरोमोद्गमम् श्रोत्र मनोहर व्रजवधू लीलामितो जल्पितम् मिथ्यास्वापमुपास्महे भगवतः क्रीडानिमीलदृशः विचित्रपत्राङ्कुरशालि बाला स्तनान्तरम् मौनि मनोन्तरम् वा अपास्य बृन्दावन पादपास्यम् उपास्य मन्यन्न विलोकयामः सार्धम् स्मृतैरमृतायमानैः आत्मायमानैर्मुरलीनिनादैः मूर्धाभिषिक्तम् मधुराकृतीनाम् बालम् कदा नाम विलोकयिष्ये शिशिरीकुरुते कदा नु नः शिखिपिञ्चाभरणः शिशुदृशोः युगलम् विगलन् मधुरस्मित मुद्रा मृदुना मुखेन्दुना कारुण्यकर्पूर कटाक्ष निरीक्षणेन तारुण्य संवलित शैशव वैभवेन आपुष्णता भुवनमद्भुत विभ्रमेण श्रीकृष्ण चन्द्र शिशिरीकुरुलोचनम् मे कदा वा कालिन्दी कुवलयदल श्यामलतराः कटाक्षा लक्ष्यन्ते किमपि करुणावीचि निचिताः कदा वा कन्दर्प प्रतिभट जटा चन्द्रशिशिराः किमप्यन्तस्तोषम् ददति मुरली केलिनिनदाः अधीरमालोकितमार्द्रजल्पितम् गतम् च गम्भीर विलासमन्तरम् अमन्दमालिङ्गितमाकुलोन्मद स्मितम् च तेनाथ वदन्ति गोपिकाः अस्तोकस्मितभरमायताक्षम् निःशेषस्तनमृदितम् व्रजाङ्गनाभिः निस्सीमस्तभगितनीलकान्तिदारम् दृश्यासम् त्रिभुवन सुन्दरम् महस्ते मयि प्रसादम् मधुरैकटाक्षैः वंशीनिनादानुचरैर्विदेहि त्वयि प्रसन्ने किमिहापरैर्नः त्वय प्रसन्ने किमिहापरैर्नः निबद्धमुग्धाञ्जलिरेष याचे निरन्त्रदैन्योन्नतमुक्तकण्ठम् दयाम्बुदे देव भवत्कटाक्ष दाक्षिण्यलेशेन सकृन्निषिञ्च हरे कृष्ण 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 हरे